सर्वेभ्य नमो नमः। सुप्रभातम्। अहं शिंदे अमूल अस्मि। लातूर मध्ये शारदा संस्कृत क्लासेस् इति नाम्ना विशेषवर्गं चालयामि। अधुना यूयं सर्वे द्रष्टुं शक्नुवन्ति। नवमी कक्षायाः छात्राः अस्माकं पुरतः सन्ति। तर्हि एते सर्वे छात्राः संस्कृतभाषायां सम्यक्तया अभ्यासं कुर्वन्ति। तथा च 100% गुणाः 20% गुणाः अपि स्वीकुर्वन्ति। अधुना विद्यालयस्य घटकचाचनी परीक्षा समाप्ता। बहवः छात्राः विद्यालयस्य परीक्षायां 100% 20% गुणाः स्वीकर्तुं शक्नुवन्तः। तर्हि अहं मनसा आनन्देन व्यक्तं करोमि। एतासादृशाः सर्वे छात्राः संस्कृतभाषायाः अध्ययनं कृत्वा संस्कृतभाषायाः सम्यक्तया ज्ञानं प्राप्तं करणीयं। तथा च गुणाः तथा च संस्कारः अपि स्वीकरणीयम् इति सर्वेषां छात्राणाम् अद्यं कर्तव्यं वर्तते। अस्तु, धन्यवादः। एकः छात्रः उक्तवान्, महोदयः भवान् ब्लाग् निर्माणं करोतु। एतस्मात् कारणात् अधुना एव ब्लाग् अहं निर्माणं कृतवान्। तस्य नाम अस्ति स्वराजकाळे। एतेन बालकेन उक्तवान्, सर ब्लाग् करोतु इति। एतस्मात् कारणात् ब्लाग् कृतवान्।